ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुवर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पाति गभस्तिभिः येष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमसोमो ह्यपाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्राचिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टमार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भो यिरदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी रुक्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथी प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्याय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तत्पचामि कराभाय वह्नये विश्वकर्मणे नमस्तमो विरम्भिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येषवैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्ष
पुरुषत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रवि प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः पश्चिन्नावसीदतिराभरू पूजयस्वैरजेकात्रो देन देवं जगत्पतिम् ते तत्त्रिगुणितं च ध्यायद्घर्षोऽपि जयिष्यसि तस्मिन् शरे महाबाहो रावणं जम्बकिष्यसि येन मत्पाददादश्चौजतामुर्जय भादतो एतच्छुक्तो महातेजाजष्टशोकोऽधवत्तदा धारयावास्य शुक्ते तो राधवत्तयतां प्रभो आदित्यं पृच्छो च पातु करं हर्षमवात्तवान् तिराचं यशुचिर्भूतो धरुरादाय विन्द्यवान् रावणं तेक्षहृष्टोन्मायोद्धारसमुपोगुमतो सोवयत्कीरमहतावखेतस्योदुदुभवत् अधरुमिरवदन्निरीक्षरारम् मुदितमनः करणं प्रहृष्यमोलः निशचरमति संशयं हृदिन्पो सुरगणमध्यगतो वचस्तरेति स्तुतिरादित्ययदज